नमस्कारः मित्राणि, संस्कृतसप्ताहस्य शुभाशयाः। अद्य गुरुसार्वभौमराघवेन्द्रस्वामीनाम् उत्तराराधनमहोत्सवः आसीत्। प्रतिवर्षे श्रावणमासस्य कृष्णपक्षस्य प्रथमातिथौ पूर्वाराधनं, द्वितीयातिथौ मध्याराधनं, तृतीयातिथौ उत्तराराधनम् इति दिनत्रयं राघवेन्द्रस्वामिनाम् आराधनमहोत्सवम् आचरन्ति। एकसप्ततिः उत्तर-षोडशशततमे वर्षे राघवेन्द्रस्वामिभिः सजीवेन वृन्दावनप्रवेशं कृतम्। तेषां मूलवृन्दावनः आन्ध्रप्रदेशस्य मन्त्रालयनगरे वर्तते, परन्तु मृत्तिकावृन्दावनं देशविदेशेषु बहवः स्थलेषु सन्ति। अस्मिन् वर्षे 350-उत्तर-300 आराधनमहोत्सवः प्रचलितः। राघवेन्द्रगुरुसार्वभौमः कलियुगस्य कामधेनुः इति एव प्रसिद्धः। अस्माकं गृहस्य समीपे एकस्मिन् देवालये आराधनमहोत्सवम् आचरन्ति। तत्र अष्टोत्तरशतनामपूजां नामसङ्कीर्तनेन सह रथोत्सवं च कृतवन्तः। पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे। नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।